स्फुरत्सहस्रारसिकातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुदर्दिशां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीमेनुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमुष्टां गदं सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठा छेदक्षरचूर्णितदिग्गजारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ञनिनादश्रवणासुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्यासनि सुखानि सन्ति इमं हरे पञ्चमहायुधानां स्तवं पठे दिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृष्टयापस्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलास्मा सुखी भवेत् तत्कृतसर्वरक्षः सशङ्खचक्रं सगणासि साङ्गं पीताम्बरकौस्तुभवत्सचिह्नं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां